राधे कृष्णा स्कंदम मुन्न अध्यायं 19 अत एकोनविंशोऽध्यायः सूतोवाच महीपतित्वदतत्कर्मगर्ह्यं विचिन्तयन्नात्मकृतं सुदुर्मनाः अहो मया नीचमनार्यवत् कृतं निरागसी ब्रह्मणि गूढतेजसी ध्रुवं तदो मे कृतदेवहेलनात् दुरध्ययं व्यसनं नादिदीर्घात् तदस्तु कामं तु अगनिष्कृताय मे यदा न कुर्यां पुनरेव मद्दा अद्यैव राज्यं बलं रुद्धकोशं प्रकोपितब्रह्मकुलानलो मे दहद्यभद्रस्य पुनर्न मे बोधे पापीयसी दीर्घजदेव गोप्यः सच्चिन्तयन्नित्यमदा शृणोद्यदा मुने सुधोक्तो निर्हृदि तक्षकाख्यः स साधु मेनेन चिरेण तक्षकान् अलं प्रसक्तस्य विरक्तिकारणम् अतो विहोयेमुम् अमुञ्चलोहं विमर्शितो हेयतया पुरस्ताद् कृष्णाङ्घ्रिसेवामधिमन्यमान उपाविशत्प्रायम् अमर्त्यनद्यां या वैलसच्छ्रीतुलसी विमिश्र कृष्णाङ्घ्रि रेणु अभ्यधिकाम्बुनेत्रे पुनादिलोकानुभयत्र शेषान् कस्तां न सेवेदमरिष्यमाणः इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्याम् दद्यौ मुकुन्दाङ्घ्रिमनन्यभावो मुनिवृदो मुक्तसमस्तसङ्गः तत्रोपजग्मुर्भुवनं पुनाना महानुभावा मुनयः सशिष्याः प्रायेण तीर्थाभिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्दग अत्रिर्वसिष्ठच्छवनः सरत्वान् अरिष्टनेमिर्भृगुरङ्गिराश्च पराशरो गादिसुतो अथ राम उदत्य इन्द्रभ्रमदित्मवाहो मेधादिर्देवल आर्षिषेणो भारद्वाजो गौतमपिप्पलादः मैत्रेय और्व कवशः कुम्भयोनिः द्वैपायनो भगवान् नारदश्च अन्ये च देवर्षि ब्रह्मऋषिवर्या राजऋषिवर्या अरुणादयश्च नानाऋषेय प्रवरान् समेतान् अभ्यर्च्य राजा शिरसा ववन्दे सुकोपविष्टेषु अथ तेषु भूयः कृतप्रणामः स्वचिकीर्षितं यद् विज्ञापयामास विविक्तचेदा उपस्थितोऽग्रे अभिगृहीतपाणिः अहो वयं धन्यतमानपाणां महत्तमानुग्रहणीयशीलाः राज्ञां कुलं ब्राह्मणपादशौचात् दूराद्विसृष्टं बद गर्ह्यकर्म तस्यैव मेघस्य परावरेशो व्यासक्तचित्तस्य गृहेष्वभीष्णं निर्वेदमूलोदिजशापरूपो यत्र प्रसक्तो भयमासु धत्ते तमोपयातं प्रतियन्तु विप्रा गङ्गा च देवी धृतचित्तमीशे द्विजोपसृष्टः कुहकस्तक्षको वा दशद्बलं गायद विष्णुगाताः पुनश्च भूयात् भगवद्यनन्देरधिप्रसङ्गच्च तदा स एष मगत्सु यां यामुपयामि सृष्टिं मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः इति स्मराजाद्यवसाय युक्तः प्राचीनमूलेषु कुशेषु धीरः उदङ्मुखो दक्षिणकूल आस्ते समुद्रपत्न्या स्वसुधन्यस्तवार एवं च तस्मिन्नरदेवदेवे प्रायोपविट्टे दिवि देवसङ्गाः रसस्य भूमौ व्यकिरन्तसूनैः मुदा मुहुर्दुन्दुभयच्च नेदुः मगर्षयो वै सम्मुभागदाये प्रसस्य साद्विद्यनुमोदमानाः ऊचु प्रजानुग्रहशीलसारा यदुत्तमश्लोकगुणाभिरूपं न वा इदं राजर्षिवर्यचित्रं भवत्सु कृष्णं समनुवृतेश ये अध्यासनं राजकिरीटजुष्टं सत्यो जगुर्भगवत्पार्श्वकामाः सर्वे वयं तावदिहास्महे अद्य कलेवरं यावदसौ विहाय लोकं परं विरजस्कं विशोकं यास्यद्ययं भागवतप्रधानक आशुद्य तदृशिगणवच परीक्षिते समं मधुच्युद्गुरुचाव्यलीकम् आभाषतैनानभियन्तियुक्तान् शुश्रूषमाणचरितानि विष्णोः समागता सर्वद एव सर्वे वेदा यदा मूर्तिधरा त्रिपृष्ठे नेहादवामुत्र च कश्चनार्थ
हृदे परानुग्रहम् आत्मशीलम् ततश्च वपृच्छमिमं विपृच्छे विश्रभ्य विभ्रा इति कृत्यतायाम् सर्वात्मना म्रियमाणै च कृत्यं शुद्धं च अमृसदाभियुक्ता तत्राववद्भगवान् व्यासपुत्रो यदृच्छया अनपेक्षः अलक्ष्यलिङ्गो निजलापतिष्ठो वृदिच्च पालैरवधूतवेषग तत्राभवद्भगवान् व्यासपुत्रो यदृच्छया गामडमानोऽनपेक्षः अलक्ष्यलिङ्गो निजलापतुष्टो वृदिच्च पालैरवधूतवेषग तन्वय्यष्टवर्षं सुकुमारपादकरोरुभाग्वंसकपोलगात्रम् चार्वायदाक्षोन्नसतुल्यकर्ण शुभ्रोवाननं कम्बुसुजातकण्डम् निगूढजत्रुं पृथुतुङ्गवक्षसम् आवर्धनाभिं वलिवल्गूदरं च दिगम्बरं वक्त्रविकीर्णकेशं प्रलम्बबाहुं समरोत्तमाभं श्यामं सदापि च वयोङ्गलक्ष्म्या वीणां मनोज्ञं रुचिरस्मितेन प्रद्युत्थिता ते मुनयः श्वासनेभ्यः तल्लक्षणज्ञा विगूढवर्चसं स विष्णुरादो अदितय आगताय तस्मै सपर्यां शिरसा जहार तदो निवृद्धा ह्यबुधा स्त्रियोर्भगा महासने शोभविवेश पूजितः संवृतस्तत्र महान् महीयसा ब्रह्म ऋषि राज ऋषि देव ऋषि संगैः व्यरोचदालं भगवान् यदेन्दुः गृहरिक्षतारानिकरे परीतः प्रशान्तमासेन मकुण्डमेधसं मुनिं नृभो भागवतोऽभ्युपेत्य प्रणम्य मूर्ध्नावहितकृताञ्जलिः नद्भागिरा सून्द्रदयान्वपृच्छते श्रीपरीक्षितुवाच अहो अद्य वयं ब्रह्मन् सत्सेव्याः क्षत्रबन्धवः कृपयातिथिरूपेण भवद्भिस्तीर्थका कृताः येषां संस्मरणात् पुंसां सत्यशुद्ध्यन्ति मयि गृहाम् किं पुनर्दर्शनस्पर्श पादशौच आसनादिभिः सान्निध्यात् ते महायोगिन् पादकानि महान्त्यभिः सत्यो नश्यन्ति वै पुंसां विष्णोरिव सुरेतराः अभिमे भगवान् प्रीतः कृष्णः पाण्डुसुतप्रियः पैतृष्यसेय प्रीत्यर्थं तद्गोत्रस्यात्तबान्धवः अन्यथा ते अव्यक्तगदेः दर्शनं नः कथं नृणाम् नितरां म्रियमाणानां संसिद्धस्य वनीयसग अथ पृच्छामि संसिद्धिं योगिनां परमङ्गुरं पुरुषस्येह यत्कार्यं म्रियमाणस्य सर्वदा यशोधव्यं मदोजव्यं यत्कर्तव्यं नृभिप्रव मर्तव्यं वदनीयं वा ब्रूहि यत्वा विपर्ययम् नूनं भगवतो ब्रह्मन् गृहेषु गृहमेदिनां न लक्ष्यते ह्यवस्थानम् अभिगोदोहनं क्वचित् सूतोवाच एवमाभाषितपृष्टः स राज्ञा सक्षणया गिरां प्रत्यभाषत धर्मज्ञो भगवान् बादरायणिः श्रीहरये नमः इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसागस्यां पारमहंस्यां संहितायां प्रथमस्कन्धे सुख आगमनं नाम एकोनविंशोऽध्यायः इति प्रथमस्कन्धसमाप्तः हरिः ओं तत्सत् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द